क्षिप्तैर्जद्वद्भिः पताक् पतागिभिः स्वोमदस्वन निर्घोषैर्वाजियुक्तैर्महारथैः तप्त काञ्चनचित्राणि चापान्यमितमिक्रमण विक्रमाः विस्फारयन्तः संहृष्टा तडित्वन्त इवाम्बुव इवाम्बुदाः जनन्यस जनन्यास्तस्तेषाम विदित्वा किं करान हतान् किं हतान् बबुवु शोक संब्रांता हा सबांदवसु सुफुर्जना ते परस्पर परसंगरशास तब तकांचन भबूषना हा अभ अभिपेतुर हनुमंतम तोरनस्था तोरनस्थम वस्तितम सृजन्तो बानवृष्टिंते अस्तागर अस्तागरजीतर निस्वता हा प्रावर्तालस इवां बोदा ृता नैरृताम्बुधा अवकीर्णस्तमान् शरवृष्टिभिः अभवत् संवृताकारः शैलराडिव वृष्टिभिः सशरान् वञ्चयामास तेषामाशु चरः कपिः रथवेगान् रतवेगांशवीराणां विचरणविमलेमबरे सतै क्रीडन्दनुष्मद्बीर् व्याग्रेय अव्याग्मीर वयोग्निर वि वयोग्निवीरप्रकाशते नुष्मद्भर्यथा मारुत प्रभुरम्बरे सकृत्वा निनदं घोरम् अत्राच हनुमान् वेगं तेषु रक्षस्तु वीर्यवान् तलेनाभिहतन् तलेनाभिहन हनत् काश्चित् पादैः काञ्चित् परन्तपः मुष्टिभिश्चाहनत् काश्चिन् काञ्चित् वय वयधारय वय धारय प्रममातोर प्रममातोर स केचित् तस्यैव नादेन तत्रैव पतिता भुवि ततस्तेष्वपन्नेषु भूमौ निपतितेषु च तस्मै यमगमत् सर्वं दिशो दशभयार्दितं विने दुर्विश्वरं बग्नी नागा निपेतुर्भुविवाजिनः भग्नी भग्नि भग्नित्रैर्भूष्य कीर्णाभवद्रतैः स्रवता रुधिरेणाथ स्रवन्त्यो दर्शिताः पति विविधैश्च स्वनैर्लङ्का ननादविकृतं तदा तान् प्रवृद्धान् विनिहत्य राक्षसान् महाबलश्चण्ड पराक्रमः कपिः युयुत्सुरन्यैः पुनरेव राक्षसैस्तदेव जगामतोरणम् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदि काव्ये सुंदरकांडे पंच चत्वारिंशः सर्गः